అందరికీ నమస్కారం. దక్షిణామూర్తి స్తోత్రం రోజు పారాయణం చేసినా లేక ఆయన ఫోటో ఇంట్లో పెట్టుకొని రోజు ఆయన వంక ఒక్క 10 నిమిషాలు చూసినా చాలు. అపరిమిత జ్ఞానాన్ని మాత్రమే కాదు, ఒకానొక సందర్భంలో మనసుకు కలిగిన కష్టంలో నుండి బయటపడేస్తాడు. మీ ఇంట్లో పిల్లలు చదువుకునే చోట్లో వాళ్లకు కనబడే విధంగా ఆయన ఫోటోని ఒకటి ఉత్తరం వైపు పెట్టండి. పిల్లలకు మంచి జ్ఞానాన్ని ప్రసాదిస్తాడు. శ్రీ దక్షిణామూర్తి కవచం. శ్రీ పార్వత్యువాచ నమస్తే స్తోత్రాయి నాథ పరమానందకారక కవచం దక్షిణామూర్తే కృపయా వద మే ప్రభో. ఈశ్వర ఉవాచ వక్ష్యేహాం దేవదేవేశి దక్షిణామూర్తమప్యయం కవచం సర్వపాపాజ్ఞం వేదాంత జ్ఞానగోచరం అనిమాది మహాసిద్ధి విధాన చతురం శుభం వేదశాస్త్ర పురాణాని కవితాతర్క ఏవ చ बहुधा देवी जायन्ति कवचस्य प्रभावतः ऋषिर्ब्रह्मा समुद्दिष्ट छन्दोऽनुष्टबुधाहृतम् देवता दक्षिणामूर्तिः परमात्मा सदाशिवः बीजं वेदादिकं चैव स्वाहा शक्तिरुदाहृता सर्वज्ञ त्वेपि देवेशि विनियोगं प्रचक्षते अध्वन्त्वनेत्रममलेन्दुकमलावतसं मांसामलद्मितसमानजटाकलापम् आनीलकण्ठमुपकण्ठमुनिप्रवीर नद्यापयन्तमवलोकय लोकनादम्। ॐ शिरो मे दक्षिणामूर्ते रव्यात्पालं महेश्वरः दृश्यौ पातु महादेवः श्रवणे चन्द्रशेखरः कपोलौ पातु मे रुद्रो नासां पातु जगद्गुरुः मुखं गौरीपतिः पातु रसनां वेदरूपधृत् दशनां स्त्रीपुरध्वंसी चोष्टां पन्नगभूषणः अधरं पातु विश्वात्मा हनुपातु जगन्मयः चुबुकं देवदेवस्तु पातु कण्ठं जटाधरः स्कन्धौ मे पातु शुद्धात्मा करौ पातु यमान्तकः कुचाग्रं करमध्यं च न खरान् शङ्कर स्वयं शृण्मे पशुपतिः पातु पार्श्वे परमपुरुषः मध्यमं पातु सर्वो मे नाभिं नारायणप्रियः कटिं पातु जगद्भर्ता शक्तिनी च मृडः स्वयं कृत्तिवासा स्वयं गुह्या मूरु पातु पिनाकधृत् जानूनि त्र्यम्बकः पातु जङ्घे पातु सदाशिवः स्मरारिः पातु मे पादौ पातु सर्वाङ्गमीश्वरः। इतीदं कवचं देवी परमानन्ददायकम् ज्ञानावागर्धदं वीर्यमणिमादिविभूतिदम् आयुरारोग्यमैश्वर्यमपमृत्युभयापहाम् प्रातः काले शुचिर्भुक्त्वा त्रिवारं सर्वदा जपेत्। नित्यं। नित्यं पूजा समायुक्ता संवत्सरमतं धृतः। जपे त्रिसन्ध्यं या विद्वान् वेदशास्त्रार्थपारगः। गद्यपद्यैस्तदा चापि नाटकः स्वयमेव हि। निर्गच्छन्ति मुकाम्बोज तस्य मेतन्न संशयः।